आसीदन्तरिक्षवंशीष्णोर्यौः सामवर्तनामध्याम्भो मध्यशः सूत्रात् तथा लोकाकल्पयन्तादीयमस्तु गोविन्दो दुःखमेव समर्पये त्वं गृहाणसन्मुखो भूत्वा प्रसीद परमेश्वर इदं फलं मया देवस्ताभिदं पुरदस्तवो तेन मे सफलावाप्तिर्भवेज्जनमनि पुंसदपुरुषेण हविकादेवाज्यमदन्मदब्बसन्तोष्यासीदाजङ्कृतमः श्रद्धविहे मुखवासार्थे एलालम् आदिशेतुं सफलतां गुरुं समर्पयामि ऋतुफलानि समर्पयामि दक्षिणाचलादेवी ओम हिरण्यगर्भः संवर्तदाग्रे भूतस्य जातः पदरेव आसीत् सदाब्धार पृथिवीं ध्यामुते माङ्कुसमै देवाः विधाविधेयं कृताय पूजाय साधुपुण्यार्थे द्रव्यदक्षिणां समर्पयामि हिरण्यगर्भगर्भस्थं हेमबीजं विभावसो आनन्दपुण्यफलदः मतः शान्तिं प्रयक्ष्य मे कृताय पूजाय साधुपुण्यार्थे द्रव्यदक्षिणां समर्पयामि। ओम यानि कानि च पापानि जन्मान्तर्गतानि च तानि सर्वाणि नश्यन्तोपदिक्षण पदे पदे भूर्भुवः सर्वेभ्यो आवाहितपूजितदेवताभ्यो नमो नमः। मानसीं प्रदक्षिणां समर्पयामि। अक्षत पुष्प लेकर के हाथ जोड़ लेना है, मंत्र पुष्पांजलि कर लेना है भगवान की। ओम हरि ओम अजदेन जदमय जन्ददेव स्थानि धर्माणि प्रथमान्यजन्य तेजनागं महिमानः सजन्तयत्रपूर्वे साध्यः सन्ति देवः नानासुगन्धपुष्पाणि धागारोद्भवानि च पुष्पाञ्जलिर्मयानन्द गृहाण परमेश्वर सर्वेभ्यो पूजित देवताभ्यो नमो नमः।